अथ तृतीयोऽध्यायः। अथ काम्यजपस्थानं कथयामि वरानने। सागरान्ते सरीतीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्याधात्र्या मूले वा मठे वृन्दावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत्समारभेत्। जाप्येन जयमाप्नोति जपसिद्धिं फलं यथा। हीनं कर्म त्यजेत् सर्वं गर्हितस्थानमेव च। श्मशाने बिल्वमूले वा वटमूलान्तिके तथा सिद्ध्यन्ति कानके मूले चूतवृक्षस्य सन्निधौ। पीतासनं मोहने तु ह्यसितं चाभिचारिके ज्ञेयं शुक्लं च क्षान्त्यर्थं वश्ये रक्तं प्रकीर्तितं। जपं हीनासनं कुर्वन् हीनकर्मफलप्रदं गुरुगीतां प्रयाणे वा सङ्ग्रामे रिपुसङ्कटे। जपं जयमवाप्नोति मरणे मुक्तिदायिका। सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रेण संशयः। गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यथा। दीक्षया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृत्तये। गुरुगीताम्भसि स्नानं तत्त्वज्ञः कुरुते सदा। स एवं सद्गुरुः साक्षात् सदसद्ब्रह्मवित्तमः। तस्य स्थानानि सर्वाणि पवित्राणि न संशयः। सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति। तत्र देवगणाः सर्वे क्षेत्रपीठे चरन्ति च। आसनस्था शयाना वा गच्छन्तस्तिष्ठन्तोऽपि वा। अश्वारूढा गजारूढा सुषुप्ता जाग्रतोऽपि वा। शुचिभूता ज्ञानवन्तो गुरुगीता जपन्ति ये। तेषां दर्शनसंस्पर्शात् दिव्यज्ञानं प्रजायते। समुद्रे वै यथातोऽयं क्षीरे क्षीरं जले जलं। भिन्ने कुम्भे यथाकाशं तथात्मा परमात्मनि। तथैव ज्ञानवान् जीवः परमात्मानि सर्वदा। ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशम्। एवं विधो महायुक्तः सर्वत्र वर्तते सदा। तस्मात् सर्वप्रकारेण गुरुभक्तिं समाचरेत्। गुरुसन्तोषणात् एव मुक्तो भवति पार्वती। अणिमादिषु भोक्तृत्वं कृपया देवि जायते। साम्येन रमते ज्ञानी दिवा वा यदि वा निशि। एवं विधौ महामौनी त्रैलोक्यं समतां व्रजेत्। अथ संसारिणः सर्वे गुरुगीताजपेन तु सर्वान् कामांस्तु भुञ्जन्ति। त्रिसत्यं मम भाषितं। सत्यं सत्यं पुनः सत्यं धर्मसारं मयोदितं। गुरुगीतासमं स्तोत्रं नास्ति तत्त्वं गुरोः परम्। गुरुर्देवो गुरुर्धर्मो गुरौ निष्ठा परं तपः। गुरोः परतरं नास्ति त्रिवारं कथयामि ते। धन्यमाता पिता धन्यो गोत्रं धन्यं कुलोद्भवः। धन्या च वसुधा देवी यत्र स्यात् गुरुभक्तता। आकल्पजन्मकोटीनां यज्ञव्रततपः क्रिया ता सर्वा सफला देवी गुरुसन्तोषमात्रतः। शरीरमिन्द्रियं प्राणश्चार्थस्वजनबन्धुता। मातृकुलं पितृकुलं गुरुरेव न संशयः। मन्दभाग्या ह्यशक्ताश्च ये जना नानुमन्वते। गुरुसेवासु विमुखा पच्यन्ते नरकेषु च। विद्याधनं बलं चैव तेषां भाग्यं निरर्थकं। येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती। ब्रह्मा विष्णुश्च रुद्रश्च देवताः पितृकिन्नराः। सिद्धचारणयक्षाश्च अन्ये च मुनयो जनाः। गुरुभावः परं तीर्थमन्यतीर्थं निरर्थकं। सर्वतीर्थमयं देवी श्रीगुरोश्चरणाम्बुजं। कन्याभोगरता मन्दा स्वकान्तायाः पराङ्मुखाः। अतः परं मया देवी कथितं न मम प्रिये। इदं रहस्यम् अस्पष्टं वक्तव्यं च वरानने।
सुगोप्यं च तवाग्रे तु ममात्मप्रीतये सति स्वामिमुख्यगणेशाद्यान् वैष्णवादींश्च पार्वती न वक्तव्यं महामाये पादस्पर्शं कुरुष्व मे अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरवो बहवः सन्ति शिष्यवित्तापहारकाः तमेकं दुर्लभं मन्ये शिष्यहृत्तापहारकं चातुर्यवान् विवेकी च आध्यात्मज्ञानवान् शुचिः मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरवो निर्मला शान्ता साधवो मितभाषिणः कामक्रोधविनिर्मुक्ता सदाचाराजितेन्द्रियाः सूचकादिप्रभेदेन गुरवो बहुधा स्मृताः स्वयं सम्यक् परीक्ष्याथ तत्त्वनिष्ठं भजेत् सुधीः वर्णजालमिदं तद्वद्बाह्यशास्त्रं तु लौकिकं यस्मिन् देवि समभ्यस्तं स गुरुः सूचकः स्मृतः वर्णाश्रमोचितां विद्यां धर्माधर्मविधायिनीं प्रवक्तारं गुरुं विद्धि वाचकं त्विति पार्वती पञ्चाक्षर्यादिमन्त्राणाम् उपदेष्टा तु पार्वती स गुरुर्बोधको भूयात् उभयोरयमुत्तमः मोहमारणवश्यादितुच्छमन्त्रोपदर्शिनं निषिद्धगुरुरित्याहुः पण्डितास्तत्त्वदर्शिनः अनित्यमिति निर्दिश्य संसारे सङ्कटालयं वैराग्यपथदर्शी यः स गुरुर्तत्त्वमस्यादिवाक्यानाम् उपदेष्टा तु पार्वती कारणाख्यो गुरुः प्रोक्तो भवरोगनिवारकः सर्वसन्देहसन्दोहनिर्मूलनविचक्षणः जन्ममृत्युभयघ्नो यः स गुरुः परमो मतः बहुजन्मकृतात् पुण्याल्लभ्यते सौ महागुरुः लब्ध्वा न पुनर्याति शिष्यः संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वप्रयत्नेन सेव्यो हि परमो गुरुः निषिद्धगुरुशिष्यस्तु दुष्टसङ्कल्पदूषितः ब्रह्मप्रलयपर्यन्तं न पुनर्याति मृत्यताम् एवं श्रुत्वा महादेवी महादेववचस्तथा अत्यन्तविह्वलमना शङ्करं परिपृच्छति नमस्ते देवदेवात्र श्रोतव्यं किञ्चिदस्ति मे श्रुत्वा तद्वाक्यमधुना भ्रंशं स्याद्विह्वलं मनः स्वयं मूढा मृत्युभीता सुकृताद्विरतिं गताः दैवान्निषिद्धगुरुगा यदि तेषां तु का गतिः श्रीमहादेव उवाच शृणु तत्त्वमिदं देवि यदा स्याद्विरतो नरः तदा सावधिकारी ते प्रोच्यते श्रुतिमस्तकैः अखण्डैकरसं ब्रह्म नित्यमुक्तं निरामयं स्वस्मिन् सन्दर्शितं येन स भवेदस्य देशिकः जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजायं परमो गुरुः मोहादिरहितः शान्तो नित्यतृप्तो निराश्रयः तृणीकृतब्रह्मविष्णुवैभवः परमो गुरुः सर्वकालविदेशेषु स्वतन्त्रो निश्चलः सुखी अखण्डैकरसास्वादतृप्तो हि परमो गुरुः द्वैताद्वैताविनिर्मुक्तस्वानुभूतिप्रकाशवान् अज्ञानान्धतमश्चेत्ता सर्वज्ञपरमो गुरुः यस्य दर्शनमात्रेण मनसः स्यात् प्रसन्नता स्वयं भूयाद्धृतिश्शान्तिः स भवेत् परमो गुरुः सिद्धिजालं समालोक्य योगिनां मन्त्रवादिनां तुच्छाकारमनोवृत्तिर्यस्यासौ परमो गुरुः स्वशरीरं शवं पश्यन् तथा स्वात्मानमद्वयं यस्त्रीकनकमोहग्नः स भवेत् परमो गुरुः मौनी वाग्मीति तत्त्वज्ञो द्विधा भूत् शृणु पार्वती न कश्चिन्मौनिना लाभो लोकेऽस्मिन् भवति प्रिये
वाग्मीतूत्कटसंसारसागरोत्तारणक्षमः यतोऽसौ संशयच्छेता शास्त्रयुक्त्यनुभूतिभिः गुरुनामजपाद्देवी बहुजन्मार्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमन्वपि श्रीगुरोः सदृशं दैवं श्रीगुरोः सदृशः पिता गुरुध्यानसमं कर्म नास्ति नास्ति महीतले कुलं धनं बलं शास्त्रं बान्धवा सोदरा इमे मरणेनोपयुज्यन्ति गुरुरेको हि तारकः कुलमेव पवित्रं स्यात् सत्यं स्वगुरुसेवया तृप्ता स्युः सकला देवा ब्रह्माद्या गुरुतर्पणात् गुरुरेको हि जानन्ति स्वरूपं देवमव्ययं तज्ज्ञानं यत्प्रसादेन नान्यथा शास्त्रकोटिभिः स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपोजपादिकं देवि सकलं बालजल्पवत् शिवं केचिद्धरिं केचिद्विधिं केचित्तु केचन शक्तिं देवमिति ज्ञात्वा विवदन्ति वृथा नराः न जानन्ति परं तत्त्वं गुरुदीक्षापराङ्मुखाः भ्रान्ता पशुसमाह्येते स्वपरिज्ञानवर्जिताः तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रिये गुरुं विना न जानन्ति मूढास्तत्परमं पदं भिद्यते हृदयग्रन्थिः छिन्द्यन्ते सर्वसंशयाः क्षीयन्ते सर्वकर्माणि गुरोः करुणया शिवे कृताया कुरु भक्तेस्तु वेदशास्त्रानुसारतः मुच्यते पातकाद्घोरात् गुरुभक्तो विशेषतः दुस्सङ्गं च परित्यज्य पापकर्म परित्यजेत् चित्तचिह्नम् इदं यस्य दीक्षा विधीयते चित्तत्यागनियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते एतल्लक्षणसंयुक्तं सर्वभूतहिते रतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते क्रियया चान्वितं पूर्वं दीक्षाजालं निरूपितं मन्त्रदीक्षाभिरर्थः साङ्गोपाङ्गशिवोदितं क्रियया स्याद्विरहितां गुरुसायुज्यदायिनीं गुरुदीक्षां विना को वा गुरुत्वाचारपालकः शक्तो न चापि शक्तो वा दैशिकाङ्घ्रिसमाश्रयात् तस्य जन्मास्ति सफलं भोगमोक्षफलप्रदम् अत्यन्तचित्तपक्वस्य श्रद्धाभक्तियुतस्य च प्रवक्तव्यमिदं देवी ममात्मप्रीतये सदा रहस्यं सर्वशास्त्रेषु गीताशास्त्रमिदं शिवे सम्यक् परीक्ष्य वक्तव्यं साधकस्य महात्मनः सत्कर्मपरिपाकाच्च चित्तशुद्धस्य धीमतः साधकस्यैव वक्तव्या गुरुगीता प्रयत्नतः नास्तिकाय कृतघ्नाय दाम्भिकाय शठाय च अभक्ताय विभक्ताय न वाच्येयं कदाचन स्त्रीलोलुपाय मूर्खाय कामोपहतचेतसे निन्दकाय न वक्तव्या गुरुगीता स्वभावतः सर्वभावप्रशमनं सर्वोपद्रववारकं जन्ममृत्युहरं देवि गीताशास्त्रमिदं शिवे श्रुतिसारमिदं देवि सर्वमुक्तं समासतः नान्यथा सद्गतिः पुंसां विना गुरुपदं शिवे बहुजन्मकृतात् पापयमर्थो न रोचते जन्मबन्धनिवृत्त्यर्थं गुरुमेव भजेत् सदा अहमेव जगत्सर्वम् अहमेव परं पदम् एतज्ज्ञानं यतो भूयात् तं गुरुं प्रणमाम्यहम् अलं विकल्पैरहमेव केवलो मयि स्थितं विश्वमिदं चराचरम् इदं रहस्यं मम येन दर्शितं स वन्दनीयो गुरुरेव केवलम् यस्यान्तं नादिमध्यं न हि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो नपुंसं न च स्त्रीं नाकारं नो विकारं न हि जनिमरणं नास्ति पुण्यं न पापं नो तत्त्वं तत्त्वमेकं सहजसमरसं सद्गुरुं तं नमामि
नित्याय सत्याय चिदात्मकाय नव्याय भव्याय परात्पराय शुद्धाय बुद्धाय निरञ्जनाय नमोऽस्य नित्यं गुरुशेखराय सच्चिदानन्दरूपाय व्यापिने परमात्मने नमः श्रीगुरुनाथाय प्रकाशानन्दमूर्तये सत्यानन्दस्वरूपाय बोधैकसुखकारिणे नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे नमस्ते नाथ भगवन् शिवाय गुरुरूपिणे विद्यावतारसंसिद्ध्यै स्वीकृतानेकविग्रह नवाय नवरूपाय परमार्थैकरूपिणे सर्वाज्ञानतमो भेदभानवे चिद्घनाय ते स्वतन्त्राय दयाक्लुप्तविग्रहाय शिवात्मने परतन्त्राय भक्तानां भव्यानां भव्यरूपिणे विवेकिनां विवेकाय विमर्शाय विमर्शिनां प्रकाशिनां प्रकाशाय ज्ञानिनां ज्ञानरूपिणे पुरस्तत्पार्श्वयोः पृष्ठे नमस्कुर्यादुपर्यधः सदा मच्चित्तरूपेण विधेहि भवदासनं श्रीगुरुं परमानन्दं वन्दे ह्यानन्दविग्रहं यस्य सन्निधिमात्रेण चिदानन्दायते मनः नमोऽस्तु गुरवे तुभ्यं सहजानन्दरूपिणे यस्य वागमृतं हन्ति विषं संसारसंज्ञकं नानायुक्तोपदेशेन तारिता शिष्यमन्ततिः तत्कृता सारवेदेन गुरुचित्पदमच्युतम् अच्युताय नमस्तुभ्यं गुरवे परमात्मने सर्वतन्त्रस्वतन्त्राय चिद्घनानन्दमूर्तये नमोच्युताय गुरवे विद्याविद्यास्वरूपिणे शिष्यसन्मार्गपटवे कृपापीयूषसिन्धवे ओमच्युताय गुरवे शिष्यसंसारसेतवे भक्तकार्यैकसिंहाय नमस्ते चित्सुखात्मने गुरुनाम समं दैवं न पिता न च बान्धवाः गुरुनाम समस्वामी नेदृशं परमं पदम् एकाक्षरप्रदातारं यो गुरुं नैव मन्यते श्वानयोनिशतं गत्वा चाण्डालेष्वपि जायते गुरुत्यागाद्भवेन्मृत्युः मन्त्रत्यागाद्दरिद्रता गुरुमन्त्रपरित्यागी रौरवं नरकं व्रजेत् शिवक्रोधात् गुरुस्त्राता गुरुक्रोधाच्छिवो नहि तस्मात् सर्वप्रयत्नेन गुरोराज्ञां न लङ्घयेत् संसारसागरसमुद्धरणैकमन्त्रं ब्रह्मादिदेवमुनिपूजितसिद्धमन्त्रं दारिद्र्यदुःखभवरोगविनाशमन्त्रं वन्दे महाभयहरं गुरुराजमन्त्रं सप्तकोटिमहामन्त्राश्चित्तविभ्रंशकारकाः एक एव महामन्त्रो गुरुरित्यक्षरद्वयम् एवमुक्त्वा महादेवः पार्वतीं पुनरब्रवीत् इदमेव परं तत्त्वं शृणु देवि सुखावहं गुरुतत्त्वमिदं देवी सर्वमुक्तं समासतः न मृषा स्यादियं देवि मदुक्तिः सत्यरूपिणी गुरुगीतासमं स्तोत्रं नास्ति नास्ति महीतले गुरुगीतामिमां देवी भवदुःखविनाशिनीं गुरुदीक्षाविहीनस्य पुरतो न पठेत् क्वचित् रहस्यमत्यन्तरहस्यमेतन्न पापिना लभ्यमिदं महेश्वरी अनेकजन्मार्जितपुण्यपाकाद्गुरोस्तु तत्त्वं लभते मनुष्यः यस्य प्रसादात् अहमेव सर्वं मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यम् अज्ञानतिमिरान्धस्य विषयक्रान्तचेतसः ज्ञानप्रभाप्रदानेन प्रसादं कुरु मे प्रभो इति श्रीगुरुगीतायां तृतीयोऽध्यायः।